अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। नामीबिया देशस्य संसदि संयुक्तसत्रं समबोधयत् प्रधानमन्त्री नरेन्द्र मोदी। तेन तत्र उद्घोषितं स्वसामर्थ्येन स्वसमयेन च जगति दक्षिणवर्तिदेशानां भवेद् विकासः। पञ्चदेशानां यात्रां विधाय तावदद्य स्वदेशं प्राप्नोति प्रधानमन्त्री। प्रधानमंत्री नरेन्द्र मोदी नामीबिया देशस्य द ऑर्डर ऑफ द मोस्ट एन्शियंट वेल्विचिया मिराबिलिस इत्याख्येन सर्वोच्च नागरिक सम्मानेन अलंकृतः जातः। प्रधानमन्त्रिणा मोदिना उक्तं द्वयोः देशयोः सम्बन्धः हीरकवत् प्रकाशितः भूयात्। एतावता 27 देशैः प्रधानमन्त्रिणः विहितं विशेष सम्माननम्। गृहमन्त्रिणः अमितशाहस्य अध्यक्षतायाम् अद्य रांचीनगरे पूर्वक्षेत्रीयपरिषदः उपवेशनम्। राज्यैः प्रस्तावितानां प्रकरणानां विषये झारखण्ड बिहार पश्चिमबंगाल ओडिशा राज्यानां प्रतिनिधिभिः सह स्यात् तत्र चर्चा। बिहार राज्य सम्बद्धस्य मतदातृसूचि पुनरीक्षणस्य विरुद्धम् अद्य उच्चतमन्यायालये वादश्रवणम्। एतस्मिन्नेव वर्षे विधानसभा निर्वाचनस्य समयसीमां यावत् कार्यसमाप्तिविषये सन्देहः प्रकटितः अस्ति याचिकायाम्। अथ च भारत-इंग्लैंड दलयोः मध्ये तृतीया निकषस्पर्धा प्रसिद्धे लॉर्ड्स क्रीडाङ्गणे अद्य आरभ्यते। भारतीय दले बुमराह इत्यसौ पुनः सम्मिलितः स्यात्। सम्प्रति तावत् निकषशृङ्खला जयक्रमपरिणामदृष्ट्या समत्वं भजमाना। साम्प्रतं वार्ताः विस्तृतीकृताः। पञ्चदेशानां यात्रां विधाय प्रधानमन्त्री नरेन्द्र मोदी नामीबिया देशात् स्वदेशं प्रति प्रस्थितः अस्ति। प्रायः अचिरादेव असौ नवदिल्लीं प्राप्नुयात्। अवधानयोग्यं यत् विदेशयात्राक्रमे प्रधानमन्त्री घाना, त्रिनिदाद एंड टोबैगो, अर्जेंटीना, ब्राजील, नामीबिया इत्येतेषां देशानां यात्रां विहितवान्। प्रधानमन्त्री यात्राक्रमे विभिन्नान् प्रमुखान् विषयान् चर्चितवान् तथा विभिन्नेषु सहमतिपत्रेषु हस्ताक्षराणि अपि विहितवान्। प्रधानमन्त्रिणः एषा विदेशयात्रा सर्वतः धनात्मिकी कथ्यमाना अस्ति। प्रधानमन्त्री नरेन्द्र मोदी नामीबिया देशस्य संसदः संयुक्तसत्रं समबोधयत्। असौ प्रथमः तादृशः भारतीय प्रधानमन्त्री संवृत्तः यः नामीबिया संसदि सम्बोधनम् अकरोत्। इतः पूर्वम् अटल बिहारी वाजपेयी वर्येण नामीबिया देशस्य यात्रा कृता आसीत्, परम् असौ तदा संसदि सम्बोधनं न कृतवान्। संसदि सम्बोधनक्रमे प्रधानमन्त्री उक्तवान् यत् भारत नामीबिया देशौ लोकतन्त्रस्य सिद्धान्तानुसारमेव कार्याचरणं सम्पादयतः। भारतीय लोकतन्त्रस्य एव शक्तिः एषा यदहम् अजस्रं तृतीयवारं प्रधानमन्त्री संवृत्तः। असौ उक्तवान् यत् जगति दक्षिणवर्तिदेशानां विकासः मूल्याधृतः स्वसमये भविष्यति। स्वतन्त्रतया समृद्धिः मानवतायै विकासरूपा भवेत्। विंशशताब्द्यां भारतीयस्वातन्त्र्येण जगत् प्रभावितं जातमासीत्। अधुना च एकविंशशताब्द्यां भारतस्य विकासः जगति इतोपि प्रभावं जनयेत् इति। G20 इत्येतस्य भारतीयाध्यक्षतावधौ अफ्रीकीयसङ्घः सदस्यत्वेन अङ्गीकृतः इति प्रधानमन्त्री सर्वान् स्मारितवान्। असौ उक्तवान् भारतदेशः आत्मविकासेन सह जगतः स्वप्नान् अपि पूर्णान् करिष्यति। प्रधानमन्त्री एतदपि उक्तवान् यत् भारतदेशः अफ्रीका महाद्वीपं केवलं संसाधनमात्रं न मनुते, प्रत्युत स्थानीयस्तरे तदीयां समृद्धिमपि कामयते। I had laid out 10 principles of our engagements with Africa. Today, I reaffirm India's full commitment to them. They are based on respect, equality, and mutual benefit.
We seek not to compete, but to cooperate. Our goal is to build together, not to take, but to grow together. We believe that Africa must not be just a source of raw materials. Africa must lead in value creation and sustainable growth. That is why we fully support Africa's Agenda 2063 for industrialization. भारतस्य पारिस्थितिकी तंत्रे सहयोगार्थं नामीबिया पक्षतः उपहाररूपेण चित्रकप्रदानमपि प्रधानमन्त्रिणा उद्धृतम्। अथ नामीबिया देशं प्रति धन्यवादः प्रकटितः। असौ विज्ञापितवान् यत् भारतस्य कूनो इत्याख्ये राष्ट्रियोद्याने चित्रकाः सर्वदृशा भारतीय ऋतुक्रमे आनुकूल्यम् आप्तवन्तः इति। India and Namibia have a powerful story of cooperation, conservation and compassion. When you help us in reintroducing cheetahs in our country, we are deeply grateful for your gift. इतः पूर्वं नामीबिया देशे ऑर्डर ऑफ द मोस्ट एन्सियंट वेल्विचिया मिराबिलिस इत्याख्येन सम्मानेन प्रधानमन्त्री नरेन्द्र मोदी शोभितः जातः। एतत् हि नामीबिया देशस्य सर्वोच्च नागरिकसम्माननम् अस्ति। पञ्चदेशानाम् एतस्मिन् स्वयात्राक्रमे चतुर्थं नागरिकसम्माननम् एतत् प्रधानमन्त्रिणा आप्तम्। अवधातव्यं यत् एतावता 27 देशाः प्रधानमन्त्रिणः नरेन्द्र मोदिनः सम्माननं विहितवन्तः इति। भारत नामीबिया देशयोः मिथः प्रतिनिधिमण्डलस्तरीया वार्ता अपि संवृत्ता। एतस्मिन् अवधौ उभयोः देशयोः मध्ये व्यापार निवेश खनिज संसाधन रक्षा सहयोग प्रभृतिषु अनेकेषु प्रमुखविषयेषु चर्चा जाता। देशयोः मिथः आंकिकीय शिक्षा क्षेत्रगता अथ हाइड्रोकार्बन क्षेत्रगता चर्चा अपि समजायत। भारत नामीबिया देशयोः मिथः आहत्य 4 सहमतिज्ञापनपत्राणि हस्ताक्षरितं गतानि। येषु ज्ञापनपत्रेषु आपदनुसारम् अनुकूलावसंरचना स्वरूपं ग्लोबल बायोफ्यूल फ्रेमवर्क इति उद्यमिता केन्द्रस्थापनम् अथ स्वास्थ्यौषधिक्षेत्राणि सम्मिलितानि सन्ति। अवधातव्यं यत् भारतीयं वाणिज्यं $600 मिलियन मितात्मकमस्ति अथ च भारतीय निवेशः $800 मिलियन मितात्मकः इति। भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः अथ केन्द्रीय मन्त्री जेपी नड्डा इत्यसौ हिमाचल प्रदेशस्य मण्डी जनपदं सम्प्राप्य जलविप्लव दुष्प्रभावितक्षेत्राणि निरीक्षितवान्। तेन सह हिमाचल प्रदेशस्य पूर्व मुख्यमन्त्री जयराम ठाकुरः अपि एतस्मिन् क्रमे उपस्थितः आसीत्। जेपी नड्डा इत्येतेन मण्डी जनपदस्य बागा इत्याख्ये ग्रामे मेघस्फोटेन अत्यधिकवृष्ट्या च दुष्प्रभावितान् जनान् सम्मिल्य दुःखं प्रकटितं। तेन उक्तं यत् भारतप्रशासनं प्रधानमन्त्रिणः नेतृत्वे आपदोद्धारकार्यार्थं सर्वथा तत्परं भवति। यदपि आर्थिकं साहाय्यं हिमाचलप्रदेशवास्तव्येभ्यः अपेक्षितं स्यात् तद् यथाशीघ्रं प्रदास्यते इति। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अन्ताराष्ट्रिय सहकारी वर्षस्य अवसरे ह्यः गुजरात मध्यप्रदेश राजस्थान राज्यानां सहकारी क्षेत्रीयाभिः महिलाभिः अथ सम्बद्धैः अन्यैः कार्यकर्तृभिः च सह सहकारी संवादं साधितवान्। संवादक्रमे अमित शाह प्राकृतिककृषेः देशस्थगोवंशस्य च विषययोः तदीयोपयोगितां समालक्ष्य स्वपक्षतः महत्त्वपूर्णपरामर्शादिकं ख्यापितवान्। तेन उक्तं यत् प्राकृतिककृषिः न केवलं शरीरं रोगमुक्तं विधातुं सहकरोति प्रत्युत कृषिगताम् उत्पादकताम् अपि संवर्धयति इति। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः आजमगढ़ जनपदे एक पेड़ मां के नाम इत्येतत् नाम एकः वृक्षः मातुर्नाम्नि इत्येतत् महनीयम् अभियानं सम्बोधयन् प्रतिपादितवान् यत् बलरामपुरे अस्माभिः प्रच्छन्नः दुष्टः निगृहीतः यः पूर्वं महिला सम्माननं छिन्न भिन्नं करोति स्म। असौ अवदत् यद् वयं समाजस्य भञ्जनं न करिष्यामः अत एव राष्ट्रविरोधमग्नानि असामाजिकतत्त्वानि तत्क्षणं नाशयिष्यामः इति। तेन ततः पृथ्वी मातुः अपि रक्षणं विधातुं
वयं तत्पराः इति सबलं निरूपितम्। भारत-इंग्लैंड-दलयोः मध्ये तृतीया निकषस्पर्धा प्रसिद्धे लॉर्ड्स क्रीडाङ्गणे अद्य आरभ्यते। भारतीयदले बुमराह इत्यसौ पुनः सम्मिलितः स्यात्। सम्प्रति निकषशृङ्खला जयक्रमपरिणामदृष्ट्या समत्वं भजमाना। तावद् इंग्लैंड-दलेन गुरुवासरात् नाम अद्य प्रभृति आरभ्यमाणायाः भारतविरुद्धायाः तृतीयनिकषस्पर्धायाः कृते जोफ्रा आर्चर इत्यस्य तीव्रकन्दुकक्षेपकस्य अन्तिमे क्रीडैकादशवर्गे समावेशः कृतः अस्ति। जोश टंग इत्यस्य स्थाने आर्चर इत्यसौ सम्प्रति इंग्लैंड-दलस्य अन्तिमे एकादशवर्गे सम्मिलितः स्यात्। आचिरादेव सम्पन्नायां द्वितीयनिकषस्पर्धायाम् अतीव महत्त्वपूर्णौ सिद्धौ क्रिस वोक्स ब्राइडन कार्स इत्येतौ अपि यथापूर्वम् इंग्लैंड-दलस्य अन्तिमे एकादशवर्गे स्तः। तावत् पञ्चनिकषस्पर्धा समन्वितायां शृङ्खलायां सम्प्रति एकामेकां स्पर्धां विजित्य दलद्वयमेव परिणामसाम्यं भजमानम् इति भवन्तः जानीयुः एव। स्मर्तव्यमेतद् यत् प्रथमायां निकषस्पर्धायाम् इंग्लैंड-दलस्य जयः जातः आसीत् तथा एस्बेस्टन् इत्यत्र जातायां द्वितीयनिकषस्पर्धायां तु समुचितप्रतीकारं प्रदर्श्य भारतीयदलेन विजयः उपार्जितः आसीत्। एतादृश्यां स्थित्यां सम्प्रति तृतीयनिकषस्पर्धां जेतुम् अथ पञ्चस्पर्धान्वितायां निकषशृङ्खलायां जयमालक्ष्य अग्रत्वमर्जितुं भारत-इंग्लैंड-दलाभ्यां स्वकीयः सम्पूर्णः प्रयासः करिष्यते। भारतीय संस्कृत्यां किं वा सनातनपरम्परायां गुरुः अधिष्ठानम् अद्वितीयं भवति। गुरुः ज्ञानाञ्जनशलाकया अज्ञानतिमिरं नाशयति, अज्ञानां च शिष्याणां ज्ञानचक्षूंषि उन्मीलयति। तस्मादेव प्राचीनकालात् सर्वे अपि शिष्याः परम्परया गुरूणाम् आलक्ष्य आदरम् अनुपालयन्ति। तामेव परम्पराम् अनुसरन्तः शिष्याः अद्यत्वे अपि गुरुपूजनं कुर्वन्ति। तावत् आषाढपूर्णिमायाम् एतत् पूजनं पर्वत्वेन आचर्यते। महर्षि वेदव्यासः यतः परमगुरुत्वेन ख्यातः तस्मादेतत् पर्व व्यासपूर्णिमा नाम्ना अपि प्रसिद्धम् इति। आधुनिके जगति संस्कृतस्य व्यापकप्रचारः कृत्रिमबुद्धिमत्तासमैः उपक्रमैः सर्वथा सुशकः। एतदर्थं च अध्यन्तर्जालं संस्कृतवाङ्मयाश्रिताः सामग्र्यः आधिक्येन स्युः। तदर्थम् अन्तर्जालादिविज्ञाः न केवलं भारते प्रत्युत अनेकदेशेषु स्वस्वसंस्कृतप्रेम प्रदर्श्य सक्रियाः लक्ष्यन्ते। एतस्मिन्नेव क्रमे रशियादेशे संस्कृतशोधादिकार्ये संलग्नः आन्द्रिय शिरोवोकोव् इत्यसौ शब्दसन्धिसमासादिविश्लेषणपराणाम् अनुप्रयोगाधृतानां परियोजनानाम् अथ रशियादेशस्य भाषायाम् 21संख्याकानाम् उपनिषदां जायमानायाः अनुवादपरियोजनायाः विषये विशिष्य ज्ञापितवान्। I am a student of Institute of Research of Sanskrit in Russian. My teacher is Marcis Gasons, and we study in Sanskrit. My Sanskrit project is Sanskrit web suite that can generate verb forms from list of verb roots. It's based on works of Soviet academic Andrei Zalezniak and work of Ivan Tolchelnikov. So we can generate a lot of verb roots. Another project is translation of Upanishads, and now I make translations of 21 Upanishad from Sanskrit to Russian. In Russia now, and many people that want to study Sanskrit, they can study here. It's possible to study by online. एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।